ओम श्री दत्तात्रेय नमः। श्री दत्तात्रेय अष्टोत्तर शतनामावली। ओम श्री दत्ताय नमः। ओम देवदत्ताय नमः। ओम ब्रह्मदत्ताय नमः। ओम विष्णुदत्ताय नमः। ओम शिवदत्ताय नमः। ओम अत्रिदत्ताय नमः। ओम आत्रेयाय नमः। ओम अत्रिवरदाय नमः। ओम अनसूयायै नमः। ओम अनसूयसूनवे नमः। ओम अवधूताय नमः। ओम धर्माय नमः। ओम धर्मपरायणाय नमः। ओम धर्मपतये नमः। ओम सिद्धाय नमः। ओम सिद्धिदाय नमः। ओम सिद्धिपतये नमः। ओम सिद्धिसेविताय नमः। ओम गुरवे नमः। ओम गुरुगम्याय नमः। ओम गुरुर्गुरुताराय नमः। ओम गरिष्ठाय नमः। ओम वरिष्ठाय नमः। ओम महिष्ठाय नमः। ओम महात्मने नमः। ओम महायोगाय नमः। ओम योगगम्याय नमः। ओम योगादेशकाराय नमः। ओम योगपतये नमः। ओम योगीशाय नमः। ओम योगाधीशाय नमः। ओम योगपारायणाय नमः। ओम योगिद्याङ्घ्रिपङ्कजाय नमः। ओम दिगम्बराय नमः। ओम दिव्यांबराय नमः। ओम पीताम्बराय नमः। ओम श्वेताम्बराय नमः। ओम चित्राम्बराय नमः। ओम बालाय नमः। ओम बालवीर्याय नमः। ओम कुमाराय नमः। ओम किशोराय नमः। ओम कन्दर्पमोहनाय नमः। ओम अर्धाङ्गलिङ्गिताङ्गनाय नमः। ओम सुरागाय नमः। ओम विरागाय नमः। ओम वीतरागाय नमः। ओम अमृतवर्षिणे नमः। ओम उग्राय नमः। ओम अनुग्रहाय नमः। ओम स्थविराय नमः। ओम स्थवीयसे नमः। ओम शान्ताय नमः। ओम अघोराय नमः। ओम मूढाय नमः। ओम ऊर्ध्वरेतसे नमः। ओम एकवक्त्राय नमः। ओम अनेकवक्त्राय नमः। ओम द्विनेत्राय नमः। ओम त्रिनेत्राय नमः। ओम द्विभुजाय नमः। ओम षड्भुजाय नमः। ओम अक्षमालिने नमः। ओम कमण्डलुधारिणे नमः। ओम शूलिने नमः। ओम ढमरुधारिणे नमः। ओम शङ्किने नमः। ओम गदिने नमः। ओम मुनये नमः। ओम मौलिने नमः। ओम विरूपाय नमः। ओम स्वरूपाय नमः। ओम सहस्रशिरसे नमः। ओम सहस्राक्षाय नमः। ओम सहस्रबाहवे नमः। ओम सहस्रायुधाय नमः। ओम सहस्रपादाय नमः। ओम सहस्रपद्मार्चिताय नमः। ओम पद्महस्ताय नमः। ओम पद्मपादाय नमः। ओम पद्मनाभाय नमः। ओम पद्ममालिने नमः। ओम पद्मगर्भारुणाक्षाय नमः। ओम पद्मकिञ्जलकवर्चसे नमः। ओम ज्ञानिने नमः। ओम ज्ञानगम्याय नमः। ओम ज्ञानविज्ञानमूर्तये नमः। ओम ध्यानिने नमः। ओम ध्याननिष्ठाय नमः। ओम ध्यानस्तिमितमूर्तये नमः। ओम धूलिधूसरिताङ्गाय नमः। ओम चन्दनलिप्तमूर्तये नमः। ओम भस्मोद्धूलितदेहाय नमः। ओम दिव्यगन्धानुलेपिने नमः। ओम प्रसन्नाय नमः। ओम प्रमत्ताय नमः। ओम प्रकृष्टार्थप्रदाय नमः। ओम अष्टैश्वर्यप्रदाय नमः। ओम वरदाय नमः। ओम वरीयसे नमः। ओम ब्रह्मणे नमः। ओम ब्रह्मरूपाय नमः। ओम विष्णवे नमः। ओम विश्वरूपिणे नमः। ओम शङ्कराय नमः। ॐ आत्मने नमः। ॐ अन्तरात्मने नमः। ॐ परमात्मने नमः। ॐ दत्तात्रेयाय नमो नमः।